पण्डिताः समदर्शिनः इत्यस्य विषयोपरि किञ्चित् विवक्षुरस्मि। अत्र प्रश्नः आयाति, पण्डिता किमर्थं समदर्शिनः भवन्ति, किमर्थम् अन्येन समदर्शिनः भवन्ति, किमर्थम् अन्ये जनाः समदर्शिनः न भवन्ति, किमर्थं पण्डिताः समदर्शिनः भवन्ति इति पापृच्छायाम् उत्तरम् एवं भवितुमर्हति, यत् यतोहि पण्डिताः क्रान्तदर्शिनः, पण्डिता विचारवन्तः, ज्ञानिनः, निःस्वार्थपराः, आत्मज्ञानसम्पन्नाः, तत्त्वज्ञाननिष्पन्नाः, दयावन्तः, कारुणिकाः, हृदयवन्तः भवन्ति, महानुभवाः भवन्ति, महानुभावाः भवन्ति, एतदर्थं पण्डितेषु समत्वं राराजते। ये पण्डिताः न सन्ति ते स्वार्थपराः, ते आत्मकेन्द्रिकाः, आत्मनः उन्नतये कार्यं कुर्वन्ति, पण्डिताः न तु आत्मनः उन्नतये कार्यं कुर्वन्ति, ते अन्येषां सुखाय कार्यं कुर्वन्ति, अन्येषां हिताय कार्यं कुर्वन्ति, जगतः कल्याणाय जीवन्ति, कार्यरताः च भवन्ति। अतः पण्डिताः अन्येभ्यः जनेभ्यः उत्तमतराः या उत्तमोत्तमाः भवन्ति। सत्यमेव अद्यस्मिन् समाजे, सम्प्रति समाजे स्वार्थपरता, सङ्कीर्णता प्रत्येकं जनं ग्रासयति, सर्वे अर्थेन मुग्धाः, मोहिताः, अन्धाः सन्ति, स्वार्थं विहाय अन्ये अपरं किमपि न जानन्ति। अतः तेभ्यः स्वार्थान्धेभ्यः जनेभ्यः समत्वं किम् आशास्मे वयं? न, वयम् एतेभ्यः स्वार्थपरेभ्यः यदि समत्वं काङ्क्षामहे तथापि प्राप्तुं न अर्हामः। केवलं ते समत्वं प्रदर्शयितुं शक्नुवन्ति येषाम् आत्मज्ञानमस्ति, ये विवेकिनः सन्ति, ये तत्त्वदर्शिनः सन्ति, ते एव समदर्शिनः भवितुम् अर्हन्ति। तत्त्वदर्शिनः जनाः सर्वान् भ्रातृरूपेण, भगिनीरूपेण पश्यन्ति, ते समदर्शिनः सन्ति, यतोहि जीवनस्य मूल्यं तेन ज्ञातं, मानवतायाः भावः तेषु विद्यते, तेषु भेदज्ञानं न भवति। अतः एते ज्ञानिनः, सुज्ञानिनः, महात्मानः सन्ति, तत्त्वदर्शिनः सन्ति, क्रान्तदर्शिनः सन्ति, विवेकिनः सन्ति, साधवः सन्ति, पण्डिताः सन्ति, गुणज्ञाः सन्ति, महात्मानः सन्ति। अतः ते समत्वं न त्यजन्ति, तेषां विचारे व्यवहारे समत्वं विराजते, राराजते, संशोभते। अतः ते सम्यक्तया समदर्शिनः भवन्ति ये पण्डिताः इति कथनं बहु सम्यक् अस्ति। एतत् सत्यं व्यावहारिकदृष्ट्या अपि एतद् द्रष्टुं समाजे प्राप्यते।
भगवान बुद्धः महान पंडितः समदर्शी आसीत्, विवेकानंदः महान समदर्शी आसीत्, रामकृष्ण परमहंसः समदर्शी आसीत्, अस्माकं अरविंद घोष महोदयः सोपि समदर्शी आसीत्। अनेके महात्मनः सन्ति, यस्य नामानि नेतुं न अधुना अहं शक्नोमि, ते सर्वे महनीय गुण संपन्नत्वात्, आत्मज्ञान परिपूर्णत्वात्, वैराग्य परिपूर्णत्वात्, प्रचुर आध्यात्मिक ज्ञान संपूर्णत्वात्, तेषां विचारे व्यवहारे सर्वत्र समत्वं प्रकटितं भवति। सत्यमेव पंडिताः समदर्शिनः सन्ति इति वाक्यं संपूर्णं सत्यं, न्यायसंगतं, ग्राह्यं। नमो नमः।